श्रीकृष्णाय परब्रह्मणे नमः। श्रीमन्नारायणीयं दशकं 92। वेदैः सर्वाणि कर्माणि अफलपरतया वर्णितानीति बुद्ध्वा तानि त्वय्यर्पितान्येव हि समनुचरन्याणि नैष्कर्म्यमीश। मा भूद्वेदैर्निषिद्धे कुहचिदपि मनः कर्म वाचां प्रवृत्तिः दुर्वर्जं चेदवाप्तं तदपि खलु भवति अर्पये चित्प्रकाशे। यस्त्वन्यः कर्मयोगः तव भजनमयः तत्र चाभीष्टमूर्तिं हृद्यां सत्त्वैकरूपां दृशति हृदि मृदि क्वापि वा भावयित्वा पुष्पैर्गन्धैर्निवेद्यैरपि च विरचितैः शक्तितो भक्तिपूतैः नित्यं वर्यां सपर्यां विदधहि विभो त्वत्प्रसादं भजेयम्। स्त्रीशूद्रास्त्वत्कथादि श्रवणविरहिता आसतां ते दयार्हाः त्वत्पादासन्नयातान् द्विजकुलजनुषो हन्त शोचाम्यशान्तान्। वृत्त्यर्थं ते यजन्तो बहुकथितमपि त्वामनाकर्णयन्तो दृप्ता विद्याभिजात्यैः किमु न विदधते तादृशं मा कृथा माम्। पापोऽयं कृष्णरामेति अभिलपति निजं गूहितुं दुश्चरित्रं निर्लज्जस्यास्य वाचा बहुतरकथनीयानि मे विघ्नितानि। भ्राता मे वन्द्यशीलो भजति किल सदा विष्णुमित्थं बुधांस्ते निन्दन्त्युच्चैर्हसन्ति त्वयि निहितमतीन् तादृशं मा कृथा माम्। श्वेतच्छायं कृते त्वां मुनिवरवपुषं प्रीणयन्ते तपोभिः त्रेतायां सृक्सृवादी अङ्कितमरुणतनुं यज्ञरूपं यजन्ते सेवन्ते तन्त्रमार्गैः विलसदरिगदं द्वापरे श्यामलाङ्गं नीलं सङ्कीर्तनाद्यैः इह कलिसमये मानुषास्त्वां भजन्ते। सोऽयं कालेयकालो जयति मुररिपो यत्र सङ्कीर्तनाद्यैः निर्यत्नैरेव मार्गैः अखिलदनचिरात् त्वत्प्रसादं भजन्ते। जातास्त्रेता कृतादौ अपि हि किल कलौ सम्भवं कामयन्ते दैवात् तत्रैव जातान् विषयविषरसैर्मा विभो वञ्चयास्मान्। भक्तास्तावत् कलौ स्युः द्रमिलभुवि ततो भूरिशस्तत्र चोच्चैः कावेरीं ताम्रपर्णीम् अनुकिलकृतमालां च पुण्यां प्रतीचीम्। हा मामप्येतदन्तर्भवम् अपि च विभो किञ्चिदञ्चत्र संत्वयि आशापाशैर्निबध्य भ्रमयन भगवन् पूरय त्वन्निषेवाम्। दृष्ट्वा धर्मद्रुहं तं कलिमपकरुणं प्राङ्महीक्षित् परीक्षित् हन्तुं व्याकृष्टखड्गोऽपि न विनिहतवान् सारवेदी गुणांशात्। त्वत्सेवाद्याशु सिद्ध्येत् असदिह न तथा त्वत्परे चैष भीरुः यत्तु प्रागेव रोगादिभिः अपहरते तत्र हा शिक्षयैनम्। गङ्गा गीता च गायत्रपि च
तुलसिका गोपिका चन्दनं तत् सालग्रामाभिपूजा परपुरुष तथा एकादशी नाम वर्णाः एतान्यष्टाप्ययत्नान्ययी कलिसमये त्वत्प्रसादप्रवृद्ध्या क्षिप्रं मुक्तिप्रदानी इत्यभिददुः ऋषयस्तेषु मां सज्जयेथाः देवर्षीणां पितॄणामपि च पुनर्ऋणी किङ्करो वास भूमन् योऽसौ सर्वात्मना त्वां शरणमुपगतः सर्वकृत्याणि हित्वा तस्योत्पन्नं विकर्मापि अखिलमपनुदसि एव चित्तस्थितस्त्वं तन्मे पापोत्थतापान् पवनपुरपते रुन्धि भक्तिं प्रणीयाः। श्रीकृष्णाय परब्रह्मणे नमः।